कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्बतवपादसरोजमूले नाकारिकिं मनसि भाग्यवताञ्जनानाम् एतावदेव जननिःस्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनाम न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एक जे भजन निस्थिर सिद्धिरास्ते यः पादयो स्तव प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुंदरीताव कीदम कारुण्यकंदलित कांति भरं कटाक्षं कंदरपगोति शुभगास्तवय सम्मोहयन्ति तरुणीर्भुवनत्रयेपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमभटाभिभवं विहाय दिव्यन्ति नन्दनवने सहलोकपालैः हन्तुः पुरामधिकलं परिपीयमानः क्रूरः कथम् न भविता गरदस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृता प्लुतशीतलस्य सर्वज्ञतां सदसिवाक्पटुताम् प्रसूते देवित्वदङ्घ्रिसरसीरुहयोः प्रणामः किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिदिभिरम्भवात्कटाक्षैः का आलोकयत्त्रिपुरसुन्दरि मामनाथं त्वयेव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैव त्वामेव देवि मनसा समनुस्मरामि त्वमेव नौमि शरणं जननित्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्त्रिपुरसुन्दरिमाङ्कदाचितु नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां किन्नाम किन्नामदुर्लभमिह त्रिपुराधिवासे माला किरीटमदमारणमाननीया तान्सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशोः परभैरवस्य पाशाकुश्वशरासन पुष्पाणा सा साक्षिणी विजयते तव मूर्ति लग्न सदातम तवाद तेज परहुकुंकुमकोणम भास्वत्टमृता शुक मध्ये त्रिको न परमामृतार्द्रम् ह्रीङ्कारमेव तव नाम तदेवरूपं गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादेः ृङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिभासरं तव पुरो मातर्जपेन्मन्त्रवितु तस्य क्षोणिभुजो भवन्ति वशगालक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभारिता जागर्तिदीर्घं वयः श्रीमत् परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत पूज्य पाद श्रीमच्छंकर भगवतः कृतौ कल्याण